ಘಟನೆಯ ಸಂದರ್ಭದಲ್ಲಿಯೇ ಹಾಗೆ ಅವರು ದರ್ಶನವನ್ನು ಕೂಡ ಮಾಡಿಕೊಂಡಿದ್ದಾರೆ ಕನಕನ ಕಿಂಡಿಯ ಮೂಲಕವೇ ಕೃಷ್ಣನ ದರ್ಶನವನ್ನು ಪಡೆದುಕೊಂಡಿದ್ದಾರೆ ಜೊತೆಗೆ ಇಡೀ ಕೃಷ್ಣನ ದೇವಸ್ಥಾನಕ್ಕೆ ಒಂದು ಸುತ್ತು ಪ್ರದಕ್ಷಿಣೆಯನ್ನು ಕೂಡ ಸಮರ್ಪಣಾ ಭಾವದಿಂದ ಮಾಡಿದ್ದಾರೆ ಅದರ ಮುಖ್ಯದ್ವಾರ ಮುಖ್ಯದ್ವಾರದ ಮೂಲಕವೂ ಕೂಡ ಕನಕನನ್ನು ವೀಕ್ಷಣೆ ಮಾಡಿದ್ದಾರೆ ಜೊತೆಗೆ ಕನಕನ ಕಿಂಡಿಯ ಮುಖಾಂತರವೂ ಕೃಷ್ಣನ ದರ್ಶನವನ್ನು ಪಡೆದುಕೊಂಡಿದ್ದಾರೆ ಕನಕನ ಕಿಂಡಿಯ ಮೂಲಕ ನಮಿಸಿದ್ದಾರೆ ಕೃಷ್ಣನಿಗೆ ಅನಂತರದಲ್ಲಿ ಕನಕ ಗೋಪುರಕ್ಕೆ ಭೇಟಿ ಕೊಟ್ಟಿದ್ದಾರೆ ಜೊತೆಗೆ ಅಲ್ಲಿನ ನಾಮ ಫಲಕಗಳನ್ನು ಕೂಡ ಅವರು ಉದ್ಘಾಟನೆ ಮಾಡಿದ್ದಾರೆ ಇದೊಂದು ಐತಿಹಾಸಿಕ ನೆನಪುಳ್ಳಂತ ನೆನಪು ಇರಿಸಿಕೊಳ್ಳಬೇಕಾದಂಥ मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बत्वा मनुसन्दधामि भगवद्गीते भवद्वेषिणीं नमोऽस्तु ते व्यास विशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलभोढः प्रज्वालितो ज्ञानमय प्रदीपः प्रपन्नपारिजाताय तोद्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय एतामृतदुहे नमः सर्वोपनिषदोगावो दोखा गोपालनन्दनः गीताम्रतम् मह वसुदेवसुतम् देवम् तं स चाणोरमर्दनम् देवकी परमानन्दम् कृष्णम् वन्दे जगल्गुरम् भीष्मद्रोण व्रता जय वह्नि कर्णेन वेलाकुला अश्वत्थामविवर्णघोरमकरा दुर्योधनावर्तिनी सोते ना खलु पाण्डवै लणनने कैवर्तकः केशवः पाराश्चर्यवच सरोजममलम् गीतार्थगन्ध हरिकथा सम्बोधनाबोधितम् लोके सज्जन षण्पदेन हरः मुदा भूयाल् भारतपङ्कजम् परिमला प्रपन्नपारिजाताय सोद्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदोगावो दोखा गोपालनन्दनः पार्थो वत्स प्रदीपः प्रपन्नपारिजाताय तोद्रवेद्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदोगावो दोखा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्मय प्रदीपः प्रपन्नपारिजाताय तोद्रवेद्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदोगावो दोखा गोपालनन्दनः पार्थो वत्सु दीर्भोय प्रदीपः प्रपन्नपारिजाताय गोद्रवेत्रैकपाणये

गावो दो दोखागो गोपालनन्दनः पार्थो वत्सुधीर्भोक्मय प्रदीपः प्रपन्न पारिजाताय तोद्रवेद्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदो ो द्रवेद्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदो गावो दोखा गोपालनन्दनः पार्थो प्रदीपः प्रपन्नपारिजाताय तो